हम आकाशवाणी के रांची केंद्र से बोल रहे हैं। आइए दोस्तों, सुनते हैं संस्कृत कार्यक्रम सुर भारती। इस कार्यक्रम के अंतर्गत आप सुनेंगे वार्ता भारतीय संस्कृति प्रसारणे दृश्य श्रव्यम माध्यमानां योगदानम। वार्ताकार हैं डॉक्टर धनंजय वासुदेव द्विवेदी। भारतीय संस्कृतेः प्रसारणे दृश्य श्रव्य माध्यमानां योगदानम्। विश्वस्य प्राचीनतम संस्कृतिषु भारतीय संस्कृतिः अन्यतमा वर्तते। अस्याः वैशिष्ट्यम् अन्यसाधारणम् अस्ति। संस्कृतिस्तावत् के इति सर्वेषां प्रबुद्धजनानां जिज्ञासा। तत्र समासेन इदं कथयितुं शक्यते यत् संस्कृतिः कस्यापि देशस्य दर्पणो भवति। सम उपसर्गपूर्वकात् क्रि धातोः इक्तिन प्रत्ययात् निष्पद्यते संस्कृतिः। सम्यक् कृतिः संस्कृतिः अर्थात् यत्र परिष्कृता आचारा व्यवहाराः भवन्ति तत्र संस्कृतिः। भारतीय संस्कृतिः परम परिष्कृता सुतराम संपन्ना भूयिष्ठं परिपुष्टा लोककल्याण विधायिनी आस्ते। भारतीय संस्कृतिः सर्वासु संस्कृतिषु प्राचीनतमा श्रेष्ठा ज्येष्ठा चास्ति। अत्र यद् वैशिष्ट्यं वरीवर्ति तदन्यत्र न। भारतीया संस्कृतिः पुरातनी वर्तते। यदा अन्ये देशाः ज्ञान विज्ञान विषये शून्याः आसन् तदा अस्माकं संस्कृतिः पूर्ण विकसिता आसीत्। भारतीया संस्कृतिः सनातन स्वरूपा वर्तते। भारतीय संस्कृतेर्महत्त्वं सर्वथा अद्वितीयम् अक्षुण्णं च। आध्यात्मिकी भावना धर्म प्राधान्यं, पारलौकिकी भावना सदाचार पालनम्, आत्मसंयमः, कर्मवादः, विचार सहिष्णुता, यज्ञविधानं, सत्यपरिपालनम्, अहिंसा पालनं, त्यागः, मातृपितृ गुरुभक्तिः प्रभृतयः भारतीय संस्कृतेः विशेषता। भारतीय संस्कृतेः स्वरूपावधारण प्रसंगे प्रथमं पदम् अवगाहते आध्यात्मिकी भावना। तिलेषु तैलमिव, पुष्पे सुगन्धिव, क्षीराज्यमिव, प्राणिषु प्राणा इव, शरीरे रक्तमिव, इयं हि तस्याः सर्वं स्वरूपम् अभिवाप्य तिष्ठति। मणिमालायां मेरुम् अभितो मणिगणा इव आध्यात्मिकीं भावनाम् अभितस्तस्याः अन्ये गुणाः अभिवर्तन्ते। आध्यात्मिकी भावना मानवं देवत्वं प्रापयति। अध्यात्म प्रवृत्तया जीवनम् उन्नतं भवति। सब्रह्मणोपनिषत्का वेदाः स्मृतयः रामायणं महाभारतं पुराणानि बौद्धानां जैनानां वा आगमाः महात्मनां वचांसि अन्यद्वा भारतीयं वाङ्मयं सर्वम् आध्यात्मिक भावनया साक्षात् असाक्षात् वा ओतप्रोतम्। मानवेषु धर्म प्राधान्यं तान् व्यवच्छेदयति पशुभ्यः। अत उक्तं धर्मो हि तेषाम् अधिको विशेषो धर्मेण हीनाः पशुभिः समानाः। जगद्धारकाणि मूलतत्त्वानि यमाख्यया व्याख्यातानि शास्त्रेषु धर्मपदवाच्यानि। मनुना धृत्यादयो 10 गुणाः धर्मनाम्ना व्याख्याताः। तद्यथा धृतिः क्षमा दमोस्तेयं शौचमिन्द्रिय निग्रहः धीर्विद्या सत्यम् अक्रोधो दशकं धर्मलक्षणम्। आचारः परमो धर्मः इति सिद्धान्तमाश्रित्य सदाचारः सर्वोत्तमं तप इति पालनीयः। अत उक्तं महाभारते वृत्तं यत्नेन संरक्षेत वित्तमेत च याति च अक्षीणो वित्ततः क्षीणो वृत्ततस्तु हतो हतः। चरित्र रक्षा संयमो दमो मनसो वशीकरणमिन्द्रियाणां नियमनं चेत्यादि गुणाः सदाचार पालने विशेषतो अवधेयाः। ब्रह्मचर्य गृहस्थ वानप्रस्थ संन्यास 4 एते आश्रमाः। स्ववयोनुरूपम् आश्रमम् आश्रयेत् तदाश्रम निर्दिष्ट नियमान् पालयेच्च। मनुष्येण सदा अनासक्ति भावनया कर्म कार्यम् इति कृतस्य कर्मणः फलावाप्तिः सुनिश्चिता। सत्कर्मणा पुण्यं दुष्कर्मणा पापं चाप्नोति। मानवः कर्मानुसारं शुभं वा जन्म लभते। सर्वासु अवस्थासु कर्मणां फलम् अवश्यम् अवाप्यते। अतस्तादृशं कार्यं यथा जीवने दुःखावाप्तिः न स्यात्। मोक्षावाप्तिः परमः पुरुषार्थः। मोक्षमधिगम्य न च पुनरावर्तन्ते मुनयः। सर्वैरैव जनैः पंचयज्ञाः दैनिककर्तव्येन अनुष्ठेयाः। यज्ञानुष्ठेयात्मप्रसादनं देवप्रसादनं चोभयं क्रियते। पंचयज्ञाः सन्ति ब्रह्मयज्ञः, देवयज्ञः, पितृयज्ञः, बलिवैश्यदेवयज्ञः, अतिथियज्ञः। मनसा वाचा कर्मणा सत्यम् उररीकुर्यात् अनुत्तिष्ठेच्च। सर्वदा सत्यं व्यवहरेत् नासत्यं सत्यमेव शाश्वतं विजयं लभते नासत्यम्। अहिंसा परमो धर्मः इत्यहिंस्यैव श्रेष्ठधर्मत्वेन अङ्गीक्रियते। अहिंस्यैव साध्या विश्वशान्तिः।
मातृदेवो भव पितृदेवो भव आचार्यदेवो भव इत्येषां देववत् पूज्यत्वम् आख्यायते। भारतीया संस्कृतिः सर्वेषां मङ्गलम् इत्थं कामयते। चिरकालतो अत्यन्तं प्रतिकूलायां परिस्थितौ भारतीया संस्कृतिः अद्यापि न सर्वथैव समुच्छिन्ना। भारतीय संस्कृतेः प्रसारणे दृश्यश्रव्यमाध्यमानां योगदानं महत्त्वपूर्णम्। दृश्यश्रव्योपकरणानि जनानां मानसिकभावानां संवेगात्मक सन्तुष्टिः भवति। वस्तुतः विभिन्नान् अमूर्तविचाराणां प्रत्ययाणां प्रक्रियाणां स्पष्टीकरणे उपकरणानि सहायकानि भवन्ति। तथ्यानि सुग्राह्यानि भवन्ति। एतानि साधनानि अभिरुचिविकासं व्यवहारपरिवर्तनं च कर्तुं समर्थानि। एतेषाम् उपकरणानां माध्यमेन समयस्य रक्षणं प्राप्तज्ञानस्य च अत्यधिकस्थायित्वं सम्भवति। एतानि साधनानि विषयस्य नीरसतां समाप्य विषयं रोचकं कर्तुं सहायकानि भवन्ति। इन्द्रियाणां प्रयोगाधारेण दृश्यश्रव्योपकरणानि त्रिभिः विभक्तानि वर्तन्ते। श्रव्योपकरणानि, दृश्योपकरणानि, दृश्यश्रव्योपकरणानि। विभिन्नान् ध्वनीन् शब्दांश्च श्रोतुम् उपयुक्तानि साधनानि श्रव्यसाधनानि भवन्ति। श्रव्योपकरणानि सन्ति आकाशवाणी, ग्रामोफोन्, ध्वनिपञ्जिका, भाषापञ्जिका, भाषाप्रयोगशाला च। जनजागरणप्रक्रियायाम् आकाशवाणी एकं प्रमुखं साधनं येन जनानां श्रवणेन्द्रियैः प्रभावी कार्यक्रमान् प्रसार्य ज्ञानं रुचिरं कर्तुं शक्यते। वर्णानां, पदार्थानां, विभिन्नतथ्यानां च स्वरूपं प्रदर्शयितुम् उपयुज्यमानानि साधनानि दृश्यसाधनानि भवन्ति। दृश्योपकरणानि सन्ति प्राकृतिकवस्तूनि, प्रतिमानि, चित्राणि, मानचित्राणि, रेखाचित्राणि, प्रदर्शनादयः। येषाम् उपकरणानां माध्यमेन द्रष्टुं श्रोतुं च उपयुक्तानि भवन्ति तानि साधनानि दृश्यश्रव्यसाधनानि। दृश्यश्रव्योपकरणानि सन्ति दूरदर्शनं, चलचित्राणि, नाटकानि, सङ्गणकयन्त्रं, वार्ताचित्रं, ध्वनिचित्रग्राहकयन्त्राणि। साम्प्रतिके वैज्ञानिके युगेऽस्मिन् दृश्यश्रव्योपकरणानां बाहुल्यम् अस्ति। यदि एतेषां प्रयोगः भारतीय संस्कृतेः प्रसारणे क्रियते तर्हि एतत् अत्यन्तम् आकर्षकं, रोचकं, बोधगम्यं, सुग्राह्यं, प्रभावी च भवेत्। वस्तुतः दृश्यश्रव्योपकरणमाध्यमैः यदि भारतीय संस्कृतिसम्बद्धानां कार्यक्रमाणां प्रसारणं भविष्यति तर्हि जनानां मध्ये भारतीय संस्कृतिं प्रति रुचिः भविष्यति। दृश्यश्रव्योपकरणान् प्रति जनानाम् आकर्षणं भवति। नवीनतथ्यानां विषये ज्ञातुं स्वाभाविकी जिज्ञासा भवति। नवीनता इति अवधारणा श्रव्यदृश्यसामग्रीषु निहिता भवति। फलतः जनाः सहजतया नूतनं ज्ञानं प्राप्तुं समर्थाः भवन्ति। दृश्यश्रव्यमाध्यमेषु दूरदर्शनस्य स्थानम् अत्यन्तं महत्त्वपूर्णम्। आकाशवाणी अपि श्रव्यमाध्यमेषु अन्यतमा। दूरदर्शने प्रसारितानां विविधकार्यक्रममाध्यमेन भारतीयसंस्कृतेः प्रसारः अभवत्। विविधानां कार्यक्रमाणां मध्ये रामायण, महाभारत, विष्णुपुराण, चाणक्य, ओं नमः शिवाय, उपनिषद्गङ्गा प्रभृतयः भारतीयसंस्कृतेः प्रसारकाः सन्ति। रामायणं तु भारतीयसंस्कृतेः प्रतिनिधिग्रन्थः। रामायणे क्वचित् दर्शनानां, क्वचित् आगमानां, क्वचित् उपनिषदां, क्वचित् स्मृतीनां, क्वचित् नीतिशास्त्रस्य, क्वचित् विज्ञानस्य, क्वचित् मनोविज्ञानस्य, क्वचित् आयुर्वेद, धनुर्वेद, ज्योतिष, मनोविज्ञान, तन्त्रादीनां सारः तत्सम्बद्धाः उपयोगिनो विषयाश्च समुपस्थास्यन्ते। आदर्शचरित्रचित्रणं रामायणस्य अद्वितीयं वैशिष्ट्यम्। किमधिकं सत्यवादित्वेन, वचनपालकत्वेन, आज्ञाकारिपुत्रत्वेन, विनीतशिष्यत्वेन, भ्रातृवत्सलत्वेन, एकपत्नीव्रतपतित्वेन, शरणागतवत्सलत्वेन, सन्मित्रत्वेन, उदारस्वामित्वेन, दीनबन्धुत्वेन, न्यायकारिभूमिपतित्वेन, लोकाराधनत्वेन च रामायणचित्रितो रामः सर्वदा सर्वथा सर्वैः सर्वत्र सततम् अनुकरणीयः, पूजनीयश्च। भारतीय साहित्यस्य गौरवं खलु महाभारतम्। महाभारते सर्वलोकप्रियत्वाय निखिलमपि वैदिकं लौकिकं च तथ्यं, दर्शनं, शास्त्रसारम्, आख्यानं, नीतिशास्त्रम्, आचारशास्त्रम्, अन्यच्चापि लोकोपयोगि तत्त्वम् अत्र संगृह्य प्रस्तूयते। श्रीमद्भगवद्गीता महाभारतस्य अंगभूतः। गीतेयं भारतीय संस्कृतेः प्राणभूता। ज्ञानगरिमान्विता गीता खलु आत्मनः स्वरूपं निरूपयति, स्थितप्रज्ञतां प्रमाणयति, निष्कामकर्मयोगं निष्पादयति, यज्ञादीनां महत्त्वम् उद्भावयति, वर्णाश्रमधर्मं प्रकाशयति, ज्ञानयोगं ज्ञापयति, भक्तियोगं भावयति, भगवतो विराट्रूपं च उद्घाटयति। उपनिषदां महत्त्वं न केवलं भारतीयैः अपितु पाश्चात्यैरपि मनीषिभिः निर्विवादम् उररीक्रियते।
उपनिषो हि भवाब्धि संतारिकाः आधिव्याधि संतप्त मानस संतर्पिकाः माया मोह निबद्ध जीवाधि विनाशन हेतवः तात्विक ज्ञान प्रभा संतानेन मानवन्तः करणं प्रदीपिकाः सुख शांति साधिकाः अभ्युदय निःश्रेयसा वाप्ति हेतवश्च सन्ति अध्यात्म मीमांसायाः दैदीप्यमान रत्नभूता इमाः। आकाशवाण्याम् अपि एतेषां कार्यक्रमाणां शृङ्खला वर्तते यैः भारतीयसंस्कृतेः प्रसारः भवति। प्रतिदिनं रामचरितमानसस्य अंशस्य प्रसारणं, शास्त्रीयसङ्गीतस्य प्रसारणं, संस्कृतवार्तानां प्रसारणं, पावर ऑफ लिसनिंग इत्यस्य प्रसारणं भारतीयसंस्कृतेः प्रसाराय एव। पावर ऑफ लिसनिंग कार्यक्रमः तु भारतीयज्ञानपरम्परायाः परिपोषकः एव। कार्यक्रमेऽस्मिन् परिचर्यिताः विषयाः सन्ति ट्रेडिशनल इंडियन केमिस्ट्री, हिस्ट्री ऑफ मैथमेटिक्स इन इंडिया, उपनिषद द फिलोसॉफिकल हेरिटेज, एंशिएंट इंडियन एग्रीकल्चरल सिस्टम, एथिक्स एंड ह्यूमन बिहेवियर, एंशिएंट पर्सपेक्टिव ऑन लीडरशिप, इंडियन नेशनल कैलेंडर, वाटर इन अथर्ववेद, ट्रेड एंड कॉमर्स इन एंशिएंट इंडिया। अतः कथयितुं शक्यते यत् भारतीय संस्कृतेः प्रसारणे दृश्यश्रव्यमाध्यमानां योगदानं महत्त्वपूर्णम् आस्ते। लोक संस्कृतिं लोक परंपराम् आधारीकृत्य च ये कार्यक्रमाः आकाशवाणीतः दूरदर्शनात् वा प्रसार्यन्ते तैरपि भारतीय संस्कृतेस्तत्त्वानि ग्रामे ग्रामे नगरे नगरे लोकानां मध्ये प्रसरति। यान् खलु अस्माकं संस्कृतिपरिचयाकानि अङ्गानि वर्तन्ते तेषां भारतीयपर्वाणां, लोकोत्सवानां, लोकगीत्य नृत्यादीनाम् अन्यासां विविधभारतीयलोककलानां च प्रसारणे दृश्यश्रव्यमाध्यमानां महद्योगदानम् अस्ति। विशालस्य भारतवर्षस्य संस्कृतौ विविधाः परम्पराः परिपाल्यन्ते, विविधप्रदेशगताः बहुविधाः उत्सवाः आमान्यन्ते। दृश्यश्रव्यमाध्यमैरेव ताः सर्वाः अशेष देशवासिनां कृते सुलभ्याः भवन्ति। दोस्तों, अभी आप सुन रहे थे संस्कृत कार्यक्रम सुर भारती। इस कार्यक्रम के अंतर्गत आपने सुनी वार्ता भारतीय संस्कृते प्रसारणे दृश्य श्रव्य माध्यमाना योगदानम। वार्ताकार थे डॉक्टर धनंजय वासुदेव द्विवेदी।